ఓం శ్రీ గురుభ్యో నమః. తటిల్లేఖాతన్వీం తపనశశి వైశ్వానరమయీం నిషణ్ణాం షణ్ణాం అప్యుపరి కమలానాం తవ కలాం మహాపద్మాటవ్యాం హృదితమలమాయేన మనసా మహాంతః పశ్యంతో దధతి परमानन्दलहरीं भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वं इति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतद्वद्रूपं सकलमरुणाभौ त्रिनयनौ कुचाभ्यामानम्रं कुटिलशशि चूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वं नेत्रस्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थिता हेते शश्वन् मुकुलितकरोत्तं समकुट विरिञ्चि पञ्चत्वं रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनो वितन्द्री विततिरपि सम्मीलितदृश महासंहारेऽस्मिन् निहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणम् असनाद्याहुतिविधिः प्रणामसंवेशः सुखमखिलमात्मार्पणदृश सपर्याय स्तव भवतु यन्मे विलसितं सुधामप्यस्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिसदमखाद्यादिविशदः कराळं यत्क्ष्वेलं कबलितवतः कालकलन न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चिं परिहरपुरः कैटभविधः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटौ प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनौ भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्वृणिभिरणिमाभ्याभिरभितः निषेवे निश्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिं